संसेवकं सदा पाठप्रवचने रतं शिष्यवात्सल्यादिगुणनिधिम् आचार्य श्रीनिधिं भजे। सर्वेभ्यो गुरुभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। विराजमान आचार्यवर्यान् सादरे प्रणिपत्य श्री विष्णु तत्त्वविनिर्णये सदागमैः वेदागमैः अवेदागमानां विरोधः च बाधः इति विषये किञ्चित् वक्तुं प्रयत्नं करोमि। सदागमैकविज्ञेयं समतीतक्षराक्षरं नारायणं सदामुखे निर्दोषाशेषसद्गुणम् इत्याकारेण श्रीमदाचार्यैः कृत मङ्गलानुष्ठाने यत् सदागमैकविज्ञेयत्वम् उक्तं तत्र विद्यमान एकशब्दस्य अर्थग्रहणं विकल्पेन क्रियते। आदौ मात्रम् इत्यर्थेन तदनन्तरं प्रधानम् इत्यर्थेन। प्रकृतमस्ति प्रधानम् इति अर्थग्रहणं। नाम सदागमैः प्रधानतया निर्णयः नारायणः इति प्रतिज्ञा कृता अस्ति। सा प्रतिज्ञा व्यर्था अप्रामाणिका इति दूषयन्ति मायावादिनः। कुतः इत्युक्ते आगमैः प्रधानतया विज्ञेयमस्ति ऐक्यं न तु नारायणः इति कारणात्। एतत् पूर्वपक्षस्य प्रपञ्चनं करोति टीकाकृत्पादः। वेदः द्विखण्डात्मकः अस्ति, कर्मकाण्डः च ब्रह्मकाण्डः इति। कर्मकाण्डः अतत्त्ववेदकः अस्ति। किमर्थम् इत्युक्ते तत्त्वम् एकमेव ब्रह्म इति। तादृश ब्रह्मबोधकत्वात् ब्रह्मकाण्डः तत्त्ववेदकः भवति। तादृश ब्रह्मातिरिक्त कर्मप्रतिपादकत्वात् कर्मकाण्डः अतत्त्ववेदकः भवति। यत् अतत्त्ववेदकः अस्ति तत् अविद्यावत् विषयकः अपि भवति। नाम अविद्यासम्बन्धी पुरुषः एव यस्य विषयस्य अधिकारी सः विषयः अविद्यावत् विषयः भवति। तादृशविषयबोधकत्वात् अविद्यावत् विषयकः भवति कर्मकाण्डः। अथवा यज्ञद्रव्याणि यज्ञकर्ता यज्ञक्रिया एते अविद्याकल्पिताः वस्तुतस्तु न सन्ति वा तर्हि तादृशविषयबोधकत्वादपि कर्मकाण्डः तत्त्ववेदकः भवति। तर्हि किं तात्पर्यम् इत्युक्ते अत्र किमपि तात्पर्यमेव नास्ति इति तात्पर्यम्। तर्हि कुतः अत्र नारायणस्य प्रतिपादनं भवितुमर्हति इति तेषां प्रश्नः। तदा वयं पृच्छामः अस्तु तर्हि कर्मकाण्डे मास्तु, ब्रह्मकाण्डः तु तत्त्ववेदकः एव भवति। तर्हि ब्रह्मकाण्डे नारायणस्य प्रतिपादनं भवतु इत्युक्ते ते वदन्ति तत्रापि न भवति। किमर्थम् इत्युक्ते ब्रह्मकाण्डे ऐक्यं प्रतिपाद्यते इति कारणात्। तत् कथं? पूर्वं किमुक्तं? तत्त्वप्रतिपादकत्वात् ब्रह्मप्रतिपादकत्वात् ब्रह्मकाण्डः इति नामधेयः इत्युक्तम्। इदानीं किम् उच्यते? ऐक्यं प्रतिपाद्यते इत्युच्यते। तर्हि स्ववचनविरोधः भवति खलु इत्युक्ते ते वदन्ति तथा न, ऐक्यमिदस्ति तत् ब्रह्मस्वरूपमेव अस्ति। तर्हि किमपि स्ववचनविरोधः नास्ति। तदा वयं पुनः पृच्छामः अस्तु तर्हि तत्र ब्रह्मकाण्डे एव उद्गीत उपासना विहिता अस्ति। ओम् उद्गीतक्षरम् उद्गीतम् उपासित इति वाक्यमस्ति। नाम ओङ्कारस्य उपासना करणीया। तर्हि ओङ्कारस्य उपासना कथम् ऐक्योपासना भवितुमर्हति इत्युक्ते ते वदन्ति ओङ्कारस्य उपासनया कर्मकाण्डोक्त कर्मानुष्ठानेन यत् स्वर्गादिकं लभ्यते तेषां समृद्धिः भवति। अथवा उपासना नाम का? मनोवृत्तिरूपा, मनन निधिध्यासनरूपा अस्ति।
तर्हि यावत् मनः ओंकारस्य उपासना करोति तावत् दुष्टविषये प्रवेशं न करोति, नाम बुद्धिशुद्धिः भवति। तादृशशुद्धबुद्धौ ऐक्योपासना सिद्ध्यति इति कारणात् ओंकारस्य उपासना अपि ऐक्योपासनार्थं सहायकमेव भवति। तदा वयं पुनः पृच्छामः, अस्तु तर्हि तत्र ब्रह्मकाण्डे एव प्राणोपासना युक्ता अस्ति। प्राणं ब्रह्मेति उपासीत इति वाक्यमस्ति। नाम प्राणप्रतीके ब्रह्मोपासना करणीया इत्यर्थः। प्राणप्रतीके ब्रह्मोपासना तदा युज्यते यदा प्राणब्रह्मणोः बिम्बप्रतिबिम्बभावः सम्भवति तावदेव। तर्हि तत्कथम् ऐक्योपासना भवितुमर्हति इत्युक्ते ते वदन्ति प्राणप्रतीके ब्रह्मोपासना न, प्राण एव ब्रह्म इति उपासना। अथवा तदा वयं पुनः पृच्छामः, तत्र कीदृशब्रह्मणः उपासना विदिता अस्ति इत्युक्ते सर्वज्ञत्वादि गुणविशिष्टब्रह्मणः एव उपासना युक्ता अस्ति। तत्कथं प्राणब्रह्मणोः ऐक्योपासना भवितुमर्हति इत्युक्ते ते वदन्ति अस्तु तर्हि अत्र सगुणब्रह्मणः एव उपासना विदिता अस्ति इति अङ्गीकुर्मः। तथापि ऐक्योपासनार्थं तदपि सहायकमेव भवति इति। तत्कथम् इत्युक्ते ऐक्योपासना या अस्ति सा क्रममुक्तिफलदायिका अस्ति। नाम क्रमेण सिद्ध्यति तत्। आदौ एव ऐक्योपासना दुस्साध्या। आदौ सगुणब्रह्मणः उपासना करणीया, कृत्वा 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 अन्ते ब्रह्म सगुणं नास्ति, निर्गुणमस्ति, निराकारमस्ति इति उपासना परिवर्तना करणीया। तदा एव ऐक्योपासना घटति इति कारणेन सगुणब्रह्मणः उपासना अपि निर्गुणब्रह्मणः उपासनार्थं सहायकमेव भवति इति। तदा तर्हि किम् अभवत् इदानीं समस्त ब्रह्मकाण्डे ब्रह्मकाण्डस्य ऐक्यपरत्वं साधितं भवति। पूर्वोक्तरीत्या समस्तकर्मकाण्डे किमपि तात्पर्यमेव नास्ति। तर्हि समस्तवेदे नारायणस्य प्रतिपादनं नास्ति इति उक्तम्। अथवा पक्षापि अस्ति। तत्र किमुच्यते इत्युक्ते समस्तवेदस्य ऐक्यपर एकवाक्यता सम्पाद्यते। तत्कथम् इत्युक्ते इदानीम् एकमेव ब्रह्म इति वाक्यमस्ति। तेन किं ज्ञायते इत्युक्ते एतत् बहुचित्रजगत् यत् दृश्यते तद् वस्तुतस्तु नास्ति एव इति। तद् वक्तव्यमस्ति। इदानीं मम उद्देशविधेयभावेन वक्तव्यं। तदर्थं कर्मकाण्डः उपयुक्तं भवति। कर्मकाण्डे जगतः वर्णनं क्रियते, कृत्वा तादृशजगत् बहुचित्रजगत् वस्तुतस्तु मिथ्या इति कथनार्थं कर्मकाण्डः उपयुक्तं भवति इति कारणात् तथा च यावत्पर्यन्तं जगतः मिथ्यात्वं न वदामः तावत्पर्यन्तं जीवब्रह्मणोः ऐक्यं न घटति इति कारणात् कर्मकाण्डः अपि ऐक्योपासनार्थं सहायकमेव भवति। इदानीं तदर्थम् आचार्यः उत्तरति न च जीवेश्वर भेदे एव तात्पर्यम् आगमस्य तत्र प्रमाणः भवति। तत्र नाम जीवेश्वर अभेद ज्ञाने इत्यर्थः। प्रमाणाभावात् नाम प्रामाण्यस्य अभावात् इत्यर्थः। नाम जीवेश्वर अभेद ज्ञाने प्रामाण्यं नास्ति इत्यर्थः। अत्र जीवेश्वर अभेदे इति पदप्रयोगः अस्ति। तत् कथं घटति इति प्रश्नः। किमर्थम् इत्युक्ते मायावादिनः जीवब्रह्मणः इति वदन्ति, न तु जीवेश्वरयोः। किं ब्रह्म निर्गुणमस्ति, निराकारमस्ति। यावत् स्वादीनां माया श्रबलं भवति तावत् ब्रह्मशब्दवाच्यं भवति, नाम ईश्वरशब्दवाच्यं भवति। तर्हि ईश्वरः मायाविशिष्टः अस्ति, जीवाः अपि मायाविशिष्टाः एव। तर्हि विशिष्टयोः ऐक्यं न घटति इति कारणात् जीवब्रह्मणोः ऐक्यं वदन्ति। तर्हि कथं जीवेश्वरयोः भेदः उक्तः आचार्यैः इति प्रश्नः। टीकाकृत्पादः उत्तरं दास्यति तत्र ईश्वरशब्देन ब्रह्म एव विवक्षितः इति। अथवा जीवेश्वरयोः एव वदामः कानुपपत्तिः। किमर्थम् इत्युक्ते ईश्वरः ईश्वर्यविशिष्टः अस्ति, जीवाः तु अन्तरङ्गविशिष्टाः सन्ति। तर्हि जीवेश्वरयोः एव ऐक्यं वदामः कानुपपत्तिः इति अन्यमुत्तरम्। तदा अत्र प्रामाण्यं कुतः इति। प्रामाण्यं कुतः इत्युक्ते यदि एकमपि वाक्यं वेदे प्रधानतया
ऐक्यप्रतिपादकत्वं स्यात् तदा अन्येषां वाक्यानां योजना कथमपि ऐक्यपरं कृत्वा सर्वेषाम् आगमानां ऐक्यपर एकवाक्यता सम्पादयितुं शक्येत परन्तु एकमपि महावाक्यं प्रधानवाक्यम् ऐक्यपरं नास्ति तर्हि कथं जीवेश्वर अभेदे ऐक्यमस्ति ऐक्यमेव प्रतिपादितम् इति वक्तुं शक्यते इति अस्माकम् उत्तरं तदा मयोदयः पृच्छन्ति तत् कथं तत्त्वमसि श्वेतकेतो इति वाक्यमस्ति खलु इत्युक्ते वयं वदामः द्वे ब्रह्मणि वेदितव्ये परा चैव अपरा च इत्यपि वाक्यमस्ति नाम द्वे ब्रह्मणि वेदितव्ये परब्रह्म च अपरब्रह्म इति द्वे ब्रह्मणि वेदितव्ये तत्र परब्रह्म नाम जीवाः इत्यर्थः जीवाः कथं ब्रह्मशब्दवाच्याः भवितुमर्हन्ति इत्युक्ते ब्रह्म नाम गुणविशिष्टः इत्यर्थः ये जीवाः अपि कथञ्चित् गुणविशिष्टाः एव इत्यकारणात् जीवाः अपि ब्रह्मशब्दवाच्याः भवन्ति तर्हि द्वे ब्रह्मणि परब्रह्म च जीवाः इति द्वे ब्रह्मणि वेदितव्ये वचनमस्ति तर्हि जीवाः ब्रह्मशब्दवाच्याः भवितुमर्हन्ति तर्हि द्वे ब्रह्मणि इति स्पष्टतया उक्तमस्ति अत्र तथा च द्वासु पर्णासु युजासकायाम् इति वाक्यमस्ति तत्र किमुच्यते इत्युक्ते देहरूपवृक्षे ब्रह्मपक्षी अपि अस्ति जीवपक्षी अपि अस्ति इति स्पष्टतया उक्तत्वात् अत्र वेदः स्पष्टतया प्रतिपादितमस्ति तर्हि कथं जीवेश्वर अभेदे एव तात्पर्यम् तदा ते वदन्ति नाम इदानीं तेन किं वदामः वयम् इत्युक्ते इदानीम् अवेदज्ञानं प्रतिरुद्धम् अभवत् वेदागमैः अवेदज्ञानं प्रतिरुद्धम् अभवत् यावत् प्रतिरुद्धम् अभवत् तदा तद् ज्ञानं सन्दिग्धम् अभवत् सन्दिग्धत्वात् अप्रामाण्यम् अथवा वेदागमानां संख्याबाहुल्यात् अवेदज्ञानं बाधितम् अभवत् इत्यपि वदामः अत्र प्रश्नः जायते अत्र यदि आगमस्य विषये चर्चा चलति तर्हि आगमदोषः अभवत् विपरीतो भवति तत्र किमुच्यते वेदागमैः अवेदागमानां प्रतिरोधः च बाधः उच्यते तत् कथं घटति तर्हि तत्र टीकायाम् इव नाम सादृशबलेन उत्तरं दत्तं वर्तते तादृशदोष इव अत्रापि उच्यते इति तर्हि मायावादिनः वदन्ति एतस्य विषये नाम दोषसाम्यात् एतदपि दोषः एव उक्तः इति अङ्गीकुर्मः तद्विषये विप्रतिपत्तिं न कुर्मः परन्तु वेदागमैः प्रतिरोधः वा बाधः वा कदा युज्यते इत्युक्ते यदा वेदागमानां समबलत्वं वा प्राबल्यं वा स्यात् परन्तु तेषां दौर्बल्यमेव अस्ति कुतः दौर्बल्यम् इत्युक्ते अनुवादकत्वात् नाम जीवेश्वर भेदः यदस्ति तद् प्रत्यक्षानुमानाभ्यामेव सिद्धति तादृश प्रमाणान्तरेण सिद्ध भेदस्य अनुवादं करोति वाक्यानि इति कारणात् तत्र अनुवादकत्वम् आयुक्तम् अनुवादकत्वात् दौर्बल्यम् तदा आचार्यः उक्तवती न च जीवेश्वर भेदः सिद्धः इति अनुवादकत्वं वेदवाक्यानाम् आगमं विना ईश्वरस्य एव सिद्धे नाम इदानीं भेदः तावत् प्रतीतिद्वयसापेक्षः जीवप्रतियोगिक ईश्वरधर्मिक ईश्वरप्रतियोगिक भेदः वा वर्तते ईश्वरधर्मिक जीवप्रतियोगिक भेदः वा वर्तते कथमपि वदन्तु प्रतीतिद्वयसापेक्षः तत्र जीवस्य प्रतीतिः प्रत्यक्षेण एव नाम साक्षिणा एव भवति इति अङ्गीकुर्मः परन्तु ईश्वरस्य प्रतीतिः प्रत्यक्षेणैव न भवति किमर्थं विप्रकृष्टत्वात् अनुमानेन न भवति इति अग्रे समर्थ्यते आगमेनैव न भवति यदि आगमेनैव भवति इति मायावादिनः उत्तरन्ति तत्र अस्माकम् उत्तरं मन्यमस्ति नाम यावत् आगमेन भवति तावत् सर्वज्ञादि विशिष्टत्वेन भवति तर्हि तैः आगमेन भवति इति वक्तुं शक्यते वयं वदामः आगमेनैव भवति तर्हि कथम् आगमं विना जीवेश्वरभेदः सिद्धः इति वेदागमानाम् अनुवादकत्वम् इति अस्माकम् उत्तरम्
इदानीम् अग्रे आचार्यः किञ्चित् अन्यरीत्या अपि वादं करोति। नाम अन्यरीत्या नाम विरुद्धरीत्या। तत्र किमुच्यते इत्युक्ते प्रत्यक्षानुमानाभ्यां सिद्धत्वे च भेदस्य तद्विरोधात् एव अप्रामाण्यं वेदागमस्य। तत्र किमुच्यते इत्युक्ते जीवेश्वरवेदः प्रत्यक्षानुमानाभ्यामेव सिद्धति इति अंगीकुर्मः। अंगीकृत्य ताभ्यामेव विरोधः तदा मायावादी नाम समबलप्रमाणविरोधः। तदा मायावादिनः उक्तवन्ति एतयोः एतेषां समबलत्वं नास्ति। कुतः इत्युक्ते आगमस्य प्राबल्यात्। कुतः प्राबल्यम् इत्युक्ते अपौरुषेयत्वात्। भवतु नाम अपौरुषेयत्वम् इत्युक्ते पौरुषे वाक्ये दोष शंक कलंक नास्ति। दोष शंक कलंक वर्जितः अस्ति पौरुषे वाक्यमिति कारणात् तस्य प्राबल्यं भवति। तर्हि प्राबल्यात् तस्य प्राबल्यात् कथं प्रत्यक्षानुमानाभ्यां विरोधः वक्तुं शक्यते। तदा आचार्यः उक्तवती तेन नाम प्रत्यक्षानुमानाभ्यां विरोधेन वेदागमस्य प्रामाण्य अभावे न च अनुवादकत्वं वेदवाक्यं। नाम यदि प्रत्यक्षानुमानयोः विरोधं कर्तुं प्रत्यक्षानुमानयोः विरोधसामर्थ्यं न स्यात् तदा तदेव न्यायेन प्रत्यक्षानुमानयोः अनुवादकत्व प्रायोजकत्व सामर्थ्यमपि न स्यात्। तदा मायावादिनः पुनः पृच्छन्ति इदानीम् आवयोः मतयोः व्यत्यासः अस्ति। इदानीं किमभवत् प्रत्यक्षानुमानाभ्यां वेदज्ञानं जातम् अवेदागमैः अवेदज्ञानं जातम् अवेदागमस्य प्राबल्यमस्ति। प्राबल्यात् प्रत्यक्षानुमानाभ्यां जनितवेदज्ञानं तस्य ज्ञानं बाधितं भवति। बाधितत्वात् तस्य प्रयोजनं वदामः अनुपयुक्तत्वं वदामः। परन्तु युष्माकं मते तथा वक्तुं न शक्यते। किमर्थम् इत्युक्ते प्रत्यक्षानुमानाभ्यां वेदज्ञानं जनितं वेदागमैरपि वेदज्ञानमेव जनितम्। एतयोः विरोधः एव नास्ति। यावत् विरोधः नास्ति तावत् प्रत्यक्षानुमानाभ्यां जनितवेदज्ञानस्य उपयुक्तत्वमेव अस्ति। यावत् उपयुक्तत्वं तिष्ठति तावत् अनुवादकत्व प्रायोजकत्व सामर्थ्यमपि तिष्ठति वा। यावत् सामर्थ्यं तिष्ठति तावत् अनुवादकत्वं भवत्येव। तदा आचार्यः उक्तवती न हि बलवतः अनुवादकत्वं दार्ढ्यहेतुत्वात्। नाम अनुवादस्य टीकाकृत्पादः विश्लेषयति तत्र अनुवादकत्वं नाम किम् पूर्वप्रवृत्त प्रमाण अवच्छिन्न विषयत्वम् इति वा वक्तव्यम् अथवा प्रतिपन्नार्थ प्रतिपादकत्वम् इति वा वक्तव्यम्। इदानीम् आदिमपक्षं पश्यामः पूर्वप्रवृत्त प्रमाण अवच्छिन्न विषयत्वम्। अत्र इदानीं यदि वेदः इत्थं वदति चेत् उदाहरणार्थम् इत्थं वदति चेत् प्रत्यक्षेण भासमान आकाशस्य नीलरूपम् अप्रामाणिकम् इति एकं वेदवचनम् अस्ति इति चिन्तयामः। अत्र पूर्वप्रवृत्त प्रमाण अवच्छिन्न विषयत्वम् आयाति। किमर्थं पूर्वप्रवृत्त प्रमाणमस्ति प्रत्यक्षं तस्य विषयः अस्ति आकाशस्य नीलरूपं तादृश विषयावच्छिन्नं विषयावच्छिन्नम् अस्ति वेदवाक्यं तर्हि तत्र पूर्वप्रवृत्त प्रमाण अवच्छिन्न विषयत्वम् आयाति। तर्हि तद् वाक्यांशः यदस्ति नाम प्रत्यक्षेण भासमान आकाशस्य नीलरूपम् इति वाक्यांशः तत्र तद् वाक्यांशः अनुवादकः इति भवति। तद् वाक्यांशस्य अनुवादकत्वात् अप्रामाणिकं प्रामाण्यं वदामः। आगमवाक्यम् अस्ति। तर्हि इदानीं प्रकृते वेदस्य विषये यावत् वेदः वदति तावत् स्वातन्त्र्येणैव वेदप्रतिपादनं करोति। एतादृशरीत्या प्रत्यक्षेण भासमान इत्यादिरीत्या न वदति स्वातन्त्र्येणैव प्रतिपादनं करोति। सुपर्णा सविता सखाया देव ब्रह्मणि वेदितव्ये इत्यत्र स्वातन्त्र्येणैव वेदस्य प्रतिपादनं क्रियते। किमर्थं स्वातन्त्र्येणैव क्रियते इत्युक्ते बलवत्वात् अन्येषां प्रमाणानाम् अपेक्षा एव नास्ति इति कारणात् स्वातन्त्र्येणैव क्रियते। तर्हि न हि बलवतः अनुवादकत्वम् इति आचार्यः उत्तरं दास्यति।
इदानीं तदा मायावदिनः पुनः उत्तरं दास्यन्ति अस्तु पूर्वप्रवृत्तप्रमाणावच्छिन्नविषयत्वरूप अनुवादकत्वं नास्ति परन्तु प्रतिपन्नार्थप्रतिपादकरूप अनुवादकत्वं तु अस्त्येव तदेव वैरत्यमिति वस्तुतस्तु वयं न आगमपरिच्छेदे ज्ञातज्ञापकत्वम् इति कथ्यते तत् वाक्यदोषः इति अस्माभिरेव अङ्गीकृतमस्ति प्रमाणपद्धतौ अङ्गीकृतमस्ति परन्तु तद् नियमः एव उक्तः तत्र तत्तु सापवादनियमः उत्सर्गनियमः अस्ति कुत्रचित् स्थले ज्ञातज्ञापकत्वं दोषः इति भवति कुत्रचित् स्थले न भवति प्रकृते न भवति इति अस्माकम् उत्तरम् किमर्थं न भवति इत्युक्ते प्रयोजनमस्ति दार्ढ्यरूपप्रयोजनमस्ति तर्हि न भवति इति नाम यावत् प्रत्यक्षानुमानाभ्यां जीवेश्वरभेदः जीवेश्वरभेदज्ञानं जनितः तावत् परमात्मेन जनितमिति वक्तव्यम् अन्यथा विरोधसामर्थ्यमेव न घटति तावत् यथार्थत्वेनैव जनितं परन्तु तद्विषये वादः जातः कुतः वादः इत्युक्ते मायावादनं प्रति वदामः भवद्भिरनुग्रहेण एव जातः यद्यपि वादः प्रसङ्गाय नास्ति तथापि जातः तदा यावत् वादः जातः तद्विषये वेदस्य विषये दार्ढ्यं प्रदातुं वेदः स्वातन्त्र्येणैव वेदस्य प्रतिपादनं करोति तर्हि किमपि वैयर्थ्यं नास्ति इति तदा पुनः मायावदिनः पृच्छन्ति अस्माकं कृपादृष्टिः एतस्य विषये अष्टमशतमानस्य अनन्तरमेव प्रसारितं सर्वत्र तत् वेदः तु नित्यः अस्ति तर्हि अष्टमशतमानस्य पूर्वकालावच्छिन्ने वेदे वैयर्थ्यं स्यात् तदा वयं सर्वेषां समयानां सर्वत्र नाम सर्वकालिकवृत्तित्वं वदामः सर्वेषां दर्शनानां सार्वकालिकवृत्तित्वं वदामः नाम कदाचित् उन्नयनं भवति कदाचित् अवनतिः भवति तत् सम्भवत्येव तर्हि अष्टमशतमानस्य पूर्वमपि मायावादस्य विद्यमानत्वात् तत् कालावच्छिन्नेपि वैयर्थ्यं नास्ति इति पुराणेषु द्रष्टुं शक्नुमः दासवर्यान्तरः अस्ति इति कृत्वा श्रीपादराजाभिः तेषां मध्वनाम्नि इत्थमुक्तमस्ति मध्वनाम्नि वेननकुमोत्तरः तर्हि तेन किं ज्ञायते प्रसिद्ध सम्प्रदायप्रवर्तकानां पूर्वमपि मायावादः आसीत् इति ज्ञायते तर्हि इदानीं कीदृश अनुवादकत्वमपि वेदवाक्येषु नास्ति इति कारणात् वेदवाक्यानां प्राबल्यं च दोषदूरत्वं वदामः तेन अवेदागमानां प्रतिरोधः भवति बाधः भवति तर्हि अभेदज्ञानमिदस्ति तस्य अर्थान्तरं करणीयः यावत् अर्थान्तरणं क्रियते आचार्यैः कृतम् अस्ति यावत् क्रियते तावत् समस्तवेदे कुत्रापि ऐक्यप्रतिपादकं नास्ति इति ज्ञायते समस्तवेदे नारायणस्य प्रतिपादनम् एव अस्ति इति ज्ञायते तर्हि आचार्यस्य प्रतिज्ञाया कृता सदागमैः प्रधानतया विज्ञेयः नारायणः इति सा प्रतिज्ञा साधिता सा प्रतिज्ञा सफला इति उक्त्वा एतत् किञ्चित् अनुवादम् आचार्याणां द्वारा सकलटिप्पणीकाराणां द्वारा मुख्यतः श्री टीकाकृत्पादगुरुवन्तर्गत भारतीयमुख्यप्राणान्तरकृतं ग्रन्थप्रतिपादिका श्री लक्ष्मीनारायणाय समर्पयामि श्रीकृष्णार्पणमस्तु हरे नमः अभ्येदागमानां सम्बन्धे यः विरोधः तस्य परिहारविषयकः अनुवादः आचार्यैरपि इदानीं सम्यक् अनुवादः कृतः इति वयं रविमहोदयः तृतीय CA अस्ति
परन्तु बहु शास्त्रनिष्ठा अस्ति। संस्कृतं किञ्चित् अधीतवान् आसीत् मम मम समीपे आगतवान्, ततः पूर्वं किञ्चित् अधीतवान् आसीत्। परन्तु अत्र आगत्य बहु कालपर्यन्तं पुनः पुनः अनुवादं कृत्वा संस्कृतभाषायाम् इतोपि धाटिं सम्पाद्य तत्त्वनिर्णय तत्त्वसंख्या तत्त्वविवेकग्रन्थयोः आत्मजम् अनुवादं कृत्वा मंगलमासमपि आचरितवान्। इदानीं भेदघट्टपर्यन्तम् अस्माकं पाठः प्रचलिष्यति। तावत्पर्यन्तमपि प्रतिदिनं समीचीनतया अनुवादं करोति, विशेषजिज्ञासामपि सः प्राप्नोति। अन्येषु आचार्येषु पाठार्थं गत्वा विशेषज्ञानं सम्पादयति। तादृशाय रविमहोदयाय आचार्याणाम् अनुग्रहं सम्प्रार्थये। तस्य इत्थमेव अध्ययनं भवतु। इदानीम् एकस्याः समापयामः। शोभा।